गणाम्बिकायै विद्महे महातपायै धीमहि तन्नो गौरी प्रचोदयात्। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात्। अस्य श्रीललितासहस्रनामस्तोत्रमहामन्त्रस्य वशिन्यादिवाग्देवता ऋषयः अनुष्टुप्छन्दः श्रीललिता महात्रिपुरसुन्दरी देवता ऐं बीजम् क्लीं शक्तिः सौः कीलकम् श्रीललिता महात्रिपुरसुन्दरी प्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् सिन्दूरारुणविग्रहाम् त्रिनयनाम् माणिक्यमौलिस्फुरत् तारानायकशेखराम् स्मितमुखीम् आपीनवक्षोर्वाम् पालिभ्याम् मणिपूर्णरत्नचषकम् रक्तोत्पलम् बिभ्रतीम् सौम्याम् रत्नघटस्थरक्तचरणाम् ध्यायेत् पराममम्बिकाम् अरुणाम् करुणातरङ्गिताक्षीम् धृतपाशाङ्कुशपुष्पभानचापाम् अणिमानिभिरावृताम् मयूकैरहमित्येव विभावये भवानीम्। ध्यायेत् पद्मासनस्थाम् विकसितवदनाम् पद्मपत्रायताक्षीम् हेमाभाम् पीतवस्त्राम् करकलितलसद्धेमपद्माम्बराङ्गीम् सर्वालङ्कारयुक्ताम् सततमभयदाम् भक्तनम्राम् भवानीम् श्रीविद्याम् शान्तमूर्तिम् सकलसुरनुताम् सर्वसम्पत्प्रदात्रीम् सकुङ्कुमविलेपनाम् मणिकचुम्बिकस्तूरिकाम् समन्दहसितेक्षणाम् शशरचापपाशाङ्कुशाम् अशेषजनमोहिनीम् अरुणमाल्यभूषाम् जपाकुसुमभासुराम् जपविधौ स्मरेदम्बिकाम्। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाशाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुण्डागसौगन्धिकलसत्कचा कुरुविन्दमनिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकलङ्काभर्गनाभिविशेषका वदनस्मरमाङ्गल्यघृततोरणचिल्लिका वक्त्रलक्ष्मीपरीवाह चलम् मीनाभलोचना नवचम्पकपुष्पाभनासादण्डविराजिता ताराकान्तितिरस्कारी नासाभरणभासुरा कदम्बमञ्जरीक्लृप्तकर्णपूरमनोहरा ताटङ्कयुगलीभूत तपनोडुपमण्डला पद्मरागशिलादर्श परिभाविकपोलभूः